लक्षिर्यस्य परिग्रह कमलभूः शूनुर्गरुत्मान्यरथः पौत्रश्चन्द्र विभूषण सुरगुरुशेषश्च शय्या पुनः ब्रह्माण्डं वरमन्दिरं सुरगणा यस्य प्रभो सेवकाः सत्रैलोक्यकुटुम्बपालनपरः कुर्याधरिर्मङ्गलम् ब्रह्मा वायुगिरीशशेषगरुडा देवेन्द्रकामौ गुरु चन्द्रार्कौ वरुणानलौ मनुयमौ वित्तेश विघ्नेश्वरौ नासत्यौ नृतिर्मरुद्रगणयुता पर्जन्यमित्रादयः सस्त्रीकासुरपुङ्गवाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् विश्वामित्रपराशरौर्वभृगवोगस्यः पुलस्त्यः क्रतुः श्रीमानत्रिमरीच्युच्चथ्यपुलहाः शक्तिर्वसिष्ठो गिराः माण्डव्योजमदग्निगौतम भरद्वाजादयस्तापसाः श्रीमद्विष्णुपदाम्बूजैकशरणाः कुर्वन्तु नो मङ्गलम् मान्धाता नहुषोऽम्बरीषसागरौ राजा पृथुर्हैहयः श्रीमान् धर्मसुतो नळो दशरथो रामो ययातिर्यदुः इक्ष्वाकुश्च विभीषणश्च भरतश्चोत्तानपादध्रुवा विद्याद्या भुवि भूभुजश्च सततं कुर्वन्तु नो मङ्गलम् श्रीमेरूर्हिमवांश्च मन्दरगिरिकैलासशैलस्थता माहेन्द्रो मलयश्च विन्ध्यनिषधौ सिंहस्तथा रैवतः सह्याद्रिर्वरगन्धमादन गिरिर्मैनाकगोमान्तक विद्याद्या भुवि भूधराश्च सततं कुर्वन्तु नो मङ्गलम् गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कृष्णा भीमरथी च फल्गुसरयू श्री गंडकी गोमती कावेरी कपिला प्रयागा किटिचा नेत्रवती इत्यादयो नद्यः श्रीहरिपादपङ्कजभुवः कुर्वन्तु नो मङ्गलम् वेदाश्चोपनिषद् गणाश्च विविधा सङ्गा पुराणान्विता वेदान्ता अपि मन्त्रतन्त्र सहितास्तर्काः स्मृतीनां गणाः काव्यालङ्कृतिनीतिनाटकयुताः शब्दाश्च नानाविधाः श्रीविष्णोर्गुणनामकीर्तनपराः कुर्वन्तु नो मङ्गलम् आदित्यादिनवग्रहा शुभकरा मेषादयो राशयो नक्षत्राणि सयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्दारितवस्तथैव दिवसाः सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् इत्येतद्वरमङ्गलाष्टकमिदं श्रीराजराजेश्वरेणाख्यातं जगदामभीष्टफलदं सर्वशुभध्वंसनं माङ्गल्यादिशुभक्रियासु सततं सन्ध्यासु वायः पठे धर्मार्थादि समस्त वांछित फलं प्राप्नोत्यसौ मानवः। लक्षिर्यस्य परिग्रह कमलभूः शूनुर्गरुत्मान्यरथः
पौत्रश्चन्द्र विभूषण सुरगुरुशेषश्च शय्या पुनः ब्रह्माण्डं वरमन्दिरं सुरगणा यस्य प्रभो सेवकाः सत्रैलोक्यकुटुम्बपालनपरः कुर्याधरिर्मङ्गलम् ब्रह्मा वायुगिरीशशेषगरुडा देवेन्द्रकामौ गुरु चन्द्रार्कौ वरुणानलौ मनुयमौ वित्तेश विघ्नेश्वरौ नासत्यौ नृतिर्मरुद्रगणयुता पर्जन्यमित्रादयः सस्त्रीकासुरपुङ्गवाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् विश्वामित्रपराशरौर्वभृगवोगस्यः पुलस्त्यः क्रतुः श्रीमानत्रिमरीच्युच्छत्यपुलहाः शक्तिर्वसिष्ठो गिराः माण्डव्योजमदग्निगौतम भरद्वाजादयस्तापसाः श्रीमद्विष्णुपदाम्बूजैकशरणाः कुर्वन्तु नो मङ्गलम् मान्धाता नहुषोऽम्बरीषसागरौ राजा पृथुर्हैहयः श्रीमान् धर्मसुतो नळो दशरथो रामो ययातिर्यदुः इक्ष्वाकुश्च विभीषणश्च भरतश्चोत्तानपादध्रुवा विद्याद्या भुवि भूभुजश्च सततं कुर्वन्तु नो मङ्गलम् श्रीमेरूर्हिमवांश्च मन्दरगिरिकैलासशैलस्थता माहेन्द्रो मलयश्च विन्ध्यनिषधौ सिंहस्तथा रैवतः सह्याद्रिर्वरगन्धमादन गिरिर्मैनाकगोमान्तक विद्याद्या भुवि भूधराश्च सततं कुर्वन्तु नो मङ्गलम् गङ्गा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कृष्णा भीमरथी च फल्गुसरयू श्री गण्डकी गोमती कावेरी कपिला प्रयागा किटिचा नेत्रवती इत्यादयो नद्यः श्रीहरिपादपङ्कजभुवः कुर्वन्तु नो मङ्गलम् वेदाश्चोपनिषद्गणाश्च विविधा सङ्गा पुराणान्विता वेदान्ता अपि मन्त्रतन्त्रसहितास्तर्काः स्मृतीनां गणाः काव्यालङ्कृतिनीतिनाटकयुताः शब्दाश्च नानाविधाः श्रीविष्णोर्गुणनामकीर्तनपराः कुर्वन्तु नो मङ्गलम् आदित्यादिनवग्रहा शुभकरा मेषादयो राशयो नक्षत्राणि सयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्दारितवस्तथैव दिवसाः सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् इत्येतद्वरमङ्गलाष्टकमिदं श्रीराजराजेश्वरेणाख्यातं जगदामभीष्टफलदं सर्वशुभध्वंसनं माङ्गल्यादिशुभक्रियासु सततं सन्ध्यासु वायः पठे धर्मार्थादिसमस्तवाञ्छितफलं प्राप्नोत्यसौ मानवः लक्षिर्यस्य परिग्रह कमलभूः शूनुर्गुरुत्मान्यरथः पौत्रश्चन्द्र विभूषण सुरगुरुशेषश्च शय्या पुनः ब्रह्माण्डं वरमन्दिरं सुरगणा
यस्य प्रभो सेवकाः सत्रैलोक्यकुटुम्बपालनपरः कुर्याधरिर्मङ्गलम् ब्रह्मा वायुगिरीशशेषगरुडा देवेन्द्रकामौ गुरु चन्द्रार्कौ वरुणानलौ मनुयमौ वित्तेश विघ्नेश्वरौ नासत्यौ नृतिर्मरुद्रगणयुता पर्जन्यमित्रादयः सस्त्रीकासुरपुङ्गवाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् विश्वामित्रपराशरौर्व भृगवोगस्यः पुलस्त्यः क्रतुः श्रीमानत्रिमरीच्युच्चथ्यपुलहाः शक्तिर्वसिष्ठो गिराः माण्डव्योजमदग्निगौतम भरद्वाजादयस्तापसाः श्रीमद्विष्णुपदाम्बूजैकशरणाः कुर्वन्तु नो मङ्गलम् मान्धाता नहुषोऽम्बरीषसागरौ राजा पृथुर्हैहयः श्रीमान् धर्मसुतो नळो दशरथो रामो ययातिर्यदुः इक्ष्वाकुश्च विभीषणश्च भरतश्चोत्तानपादध्रुवा वित्याद्या भुवि भूभुजश्च सततं कुर्वन्तु नो मङ्गलम् श्रीमेरूर्हिमवांश्च मन्दरगिरिकैलासशैलस्थता माहेन्द्रो मलयश्च विन्ध्यनिषधौ सिंहस्तथा रैवतः सह्याद्रिर्वरगन्धमादन गिरिर्मैनाकगोमान्तक विद्याद्या भुवि भूधराश्च सततं कुर्वन्तु नो मङ्गलम् गङ्गा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कृष्णा भीमरथी च फल्गुसरयू श्री गण्डकी गोमती कावेरी कपिला प्रयागा किटिचा नेत्रवती इत्यादयो नद्यः श्रीहरिपादपङ्कजभुवः कुर्वन्तु नो मङ्गलम् वेदाश्चोपनिषद्गणाश्च विविधा सङ्गा पुराणान्विता वेदान्ता अपि मन्त्रतन्त्रसहितास्तर्काः स्मृतीनां गणाः काव्यालङ्कृतिनीतिनाटकयुताः शब्दाश्च नानाविधाः श्रीविष्णोर्गुणनामकीर्तनपराः कुर्वन्तु नो मङ्गलम् आदित्यादिनवग्रहा शुभकरा मेषादयो राशयो नक्षत्राणि सयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्दारितवस्तथैव दिवसाः सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् इत्येतद्वरमङ्गलाष्टकमिदं श्रीराजराजेश्वरेणाख्यातं जगदामभीष्टफलदं सर्वशुभध्वंसनं माङ्गल्यादिशुभक्रियासु सततं सन्ध्यासु वायः पठे धर्मार्थादि समस्तवाञ्छितफलं प्राप्नोत्यसौ मानवः लक्षिर्यस्य परिग्रह कमलभूः शूनुर्गुरुत्मान्यरथः पौत्रश्चन्द्रविभूषणसुरगुरुशेषश्च शय्या पुनः ब्रह्माण्डं वरमन्दिरं सुरगणा यस्य प्रभो सेवकाः सत्रैलोक्यकुटुम्बपालनपरः कुर्याधरिर्मङ्गलम् ब्रह्मा
शेष गरुड़ा देवेंद्र कामौ गुरु चंद्रार्कौ वरुणानलौ मनुयमौ वित्तेश विघ्नेश्वरौ नासत्यौ नृतिर्मरुद्रगणयुता पर्जन्यमित्रादयः सस्त्रीकासुरपुङ्गवाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् विश्वामित्रपराशरौर्व भृगवोगस्यः पुलस्त्यः क्रतुः श्रीमानत्रिमरीच्युच्चथ्यपुलहाः शक्तिर्वसिष्ठो गिराः माण्डव्योजमदग्निगौतम भरद्वाजादयस्तापसाः श्रीमद्विष्णुपदाम्बूजैकशरणाः कुर्वन्तु नो मङ्गलम् मान्धाता नहुषोऽम्बरीषसागरौ राजा पृथुर्हैहयः श्रीमान् धर्मसुतो नलो दशरथो रामो ययातिर्यदुः इक्ष्वाकुश्च विभीषणश्च भरतश्चोत्तानपादध्रुवा विद्याद्या भुवि भूभुजश्च सततं कुर्वन्तु नो मङ्गलम् श्रीमेरूर्हिमवांश्च मन्दरगिरिकैलासशैलस्थता माहेन्द्रो मलयश्च विन्ध्यनिषधौ सिंहस्तथा रैवतः सह्याद्रिर्वरगन्धमादन गिरिर्मैनाकगोमान्तक विद्याद्या भुवि भूधराश्च सततं कुर्वन्तु नो मङ्गलम् गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कृष्णा भीमरथी च फल्गुसरयू श्री गंडकी गोमती कावेरी कपिला प्रयागा किटिचा नेत्रवती इत्यादयो नद्यः श्रीहरिपादपङ्कजभुवः कुर्वन्तु नो मङ्गलम् वेदाश्चोपनिषद्गणाश्च विविधा सङ्गा पुराणान्विता वेदान्ता अपि मन्त्रतन्त्रसहितास्तर्काः स्मृतीनां गणाः काव्यालङ्कृतिनीतिनाटकयुताः शब्दाश्च नानाविधाः श्रीविष्णोर्गुणनामकीर्तनपराः कुर्वन्तु नो मङ्गलम् आदित्यादिनवग्रहा शुभकरा मेषादयो राशयो नक्षत्राणि सयोगकाश्च तिथयस्तद्देवतास्तद्गणाः मासाब्दारितवस्तथैव दिवसाः सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् इत्येतद्वरमङ्गलाष्टकमिदं श्रीराजराजेश्वरेणाख्यातं जगदामभीष्टफलदं सर्वशुभध्वंसनं माङ्गल्यादिशुभक्रियासु सततं सन्ध्यासु वायः पठे धर्मार्थादि समस्त वांछित फलं प्राप्नोत्यसौ मानवः इति श्री राजराजेश्वर यति विरचितं मंगलाष्टकं संपूर्णम्।